सर्वशास्त्र प्रवक्तारं भार्गवं प्रणमाम्यहम् नीलांजन समाभासं प्रपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं तं नमामि शनैश्वरम् अर्धकायं महावीर्यं चन्द्रादित्यमर्दनं सिंहकार्गसम्भूतं तं राहुं प्रणमाम्यहम् पलाशपुष्पसङ्काशं तारकाग्रहमास्तकं रौद्रं रौद्रमकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं या पठेत् सुस्माहिता दिवा वा यदि वा रात्रो विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेत् दुःखसुखनाशनम् ऐन्द्रेश्वरमतुलं तेषामारोग्यं पुष्टिवर्धनम्। ओम बोलिए नवग्रह